श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे चतुस्सप्ततितमः सर्गः। नारदात् कारणश्रुतिः। तथा तु करुणं तस्य द्विजस्य परिदेवनं शुश्राव राघवः सर्वं दुःखशोकसमन्वितम्। स दुःखेन च सन्तप्तः मन्त्रिणस्तान् उपाह्वयतु वसिष्ठं वामदेवं च भ्रातरौ सह नैगमान्। ततो द्विजा वसिष्ठेन सार्धम् अष्टौ प्रवेशिताः राजानं देवसङ्काशं वर्धस्वेति ततो ब्रुवन्। मार्कण्डेयोऽथ मौद्गल्यः वामदेवश्च काश्यपः कात्यायनोऽथ जाबालिः गौतमो नारदस्तथा। ये ते द्विजर्षभाः सर्वे आसनेषु उपवेशिताः। महर्षीन् तमनुप्राप्तान् अभिवाद्य कृताञ्जलिः मन्त्रिणो नैगमांश्चैव यथार्हम् अनुकूलतः। तेषां समुपविष्टानां सर्वेषां दीप्ततेजसां राघवः सर्वमाचष्टे द्विजोऽयम् उपरोधते। तस्य तद्वचनं श्रुत्वा राज्ञो दीनस्य नारदः प्रत्युवाच शुभं वाक्यं ऋषीणां सन्निधौ नृपम्। शृणु राजन् यथा काले प्राप्तो बालस्य संक्षयः श्रुत्वा कर्तव्यतां राजन् कुरुष्व रघुनन्दन। पुरा कृतयुगे राजन् ब्राह्मणा वै तपस्विनः अब्राह्मणस्तदा राजन् न तपस्वी कथञ्चन। तस्मिन् युगे प्रज्वलिते ब्रह्मभूते त्वनावृते अमृत्यवस्तदा सर्वे जग्निरे दीर्घदर्शिनः। ततः त्रेतायुगं नाम मानवानां वपुष्मतां क्षत्रियास्तत्र जायन्ते पूर्णेन तपसान्विताः। वीर्येण तपसा चैव तेऽधिकाः पूर्वजन्मनि मानवा ये महात्मानस्त्वत्र त्रेतायुगे युगे। ब्रह्मक्षत्रं च तत्सर्वं यत्पूर्वम् अपरं च यत् युगयोरुभयोरासीत् समवीर्यसमन्वितम्। अपश्यंस्तु न ते सर्वे विशेषम् अधिकं ततः स्थापनं चक्रिरे तत्र चातुर्वर्ण्यस्य सम्मतम्। तस्मिन् युगे प्रज्वलिते धर्मभूते ह्यनावृते अधर्मः पादमेकं तु पातयत् पृथिवीतले। अधर्मेण हि संयुक्तः तेजो मन्दं भविष्यति आमिषं यच्च पूर्वेषां राजसं च मलं भृशम्। अनृतं नाम तद्भूतं
पादेन पृथिवीतले अनृतं पातयित्वा तु पादमेकम् अधर्मतः ततः प्रादुष्कृतं पूर्वम् आयुषः परिनिष्ठितम् पतिते त्वनृते तस्मिन् अधर्मे च महीतले शुभान्येवाचरल्लोकः सत्यधर्मपरायणः त्रेतायुगे च वर्तन्ते ब्राह्मणाः क्षत्रियाश्च ये तपोतप्यन्ते सर्वे शुश्रूषाम् अपरे जनाः स्वधर्मः परमस्तेषां वैश्यशूद्रं समागमतु पूजां च सर्ववर्णानां शूद्राश्चक्रुर्विशेषतः ये तस्मिन्नन्तरे तेषाम् अधर्मे चानृते च ततः पूर्वे भृशं ह्रासम् अगमत् नृपसत्तमा ततः पादमधर्मः सद्वितीयम् अवतारयत् ततो द्वापरसंज्ञास्य युगस्य समजायत तस्मिन् द्वापरसंज्ञे तु वर्तमाने युगक्षये अधर्मश्चानृतं चैव ववृधे पुरुषर्षभा तस्मिन् द्वापरसंख्याते तपो वैश्यान् समाविशत् त्रिभ्यो युगेभ्यस्त्रीन् वर्णान् क्रमाद्वै तपाविशत् त्रिभ्यो युगेभ्यस्त्रीन् वर्णान् धर्मश्च परिनिष्ठितः न शूद्रो लभते धर्मं युगतस्तु नरर्षभ हीनवर्णो नृपश्रेष्ठ तप्यते सुमहत् तपः भविष्यच्छूद्रयोन्यां वै तपश्चर्या कलौ युगे अधर्मः परमो राजन् द्वापरे शूद्रजन्मनः स वै विषयपर्यन्ते तव राजन्महातपाः अद्य तप्यति दुर्बुद्धिः तेन बालवधो ह्ययम् यो ह्यधर्मम् अकार्यं वा विषये पार्थिवस्य तु करोति चाश्रीमूलं तत् पुरे वा दुर्मतिर्नरः क्षिप्रं च नरकं याति स च राजा न संशयः अधीतस्य च तप्तस्य कर्मणः सुकृतस्य च षष्ठं भजति भागं तु प्रजाधर्मेण पालयन् षड्भागस्य च भोक्तासौ रक्षते न प्रजाः कथम् सत्वं पुरुषशार्दूल मार्गस्व विषयं स्वकं दुष्कृतं यत्र पश्येथाः तत्र यत्नं समाचर एवं चेद्धर्मवृद्धिश्च नृणां चायुर्विवर्धनं भविष्यति नरश्रेष्ठ बालस्यास्य च जीवितम् इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 74तमः सर्गः।